अथाशीतितमः सर्गः। अथ भूमिप्रदेशज्ञाः सूत्रकर्मविशारदाः स्वकर्माभिरताः शूराः खनकायन्त्रकास्तथा कर्मान्तिकास्थपतयः पुरुषायन्त्रकोविदाः तथा वर्धकयश्चैव मार्गिणो वृक्षतक्षकाः सूपकाराः सुधाकारा वंशचर्मकृतस्तथा समर्था ये च द्रष्टारः पुरतश्च प्रतस्थिरे स तु हर्षात्तमुद्देशम् जनौघो विपुलः प्रयान् अशोभत महावेगः सागरस्येव पर्वणि ते स्ववारम् समास्थाय वर्त्मकर्मणि कोविदाः करणैर्विविधोपेतैः पुरस्तात् सम्प्रतस्थिरे लतावल्लीश्च गुल्मांश्च स्थाणूनश्मन एव च जनास्ते चक्रिरे मार्गम् छिन्दन्तो विविधान् द्रुमान् अवृक्षेषु च देशेषु केचिद्वृक्षाणरोपयन् केचित् कुठारैष्टङ्कैश्च दात्रैश्छिन्दन् क्वचित् अपरे वीरणस्तम्भान् बलिनो बलवत्तराः विधमन्ति स्म दुर्गाणि स्थलानि च ततस्ततः अपरे पूरयन् कूपान् पांसुभिश्वभ्रमायतम् निम्नभागांस्तथैवाशु समांश्चक्रुः समन्ततः बबन्धुर्बन्धनीयांश्च क्षोद्यान् सञ्चुक्षुदुस्तथा बिभिदुर्भेदनीयांश्च तांस्तान् देशान्नरास्तदा अचिरेण तु कालेन परिवाहान् बहूदकान् चक्रुर्बहुविधाकारान् सागरप्रतिमान् बहून् निर्जलेषु च देशेषु खानयामासुरुत्तमान् उदपानान् बहुविधान् वेदिका परिमण्डितान् ससुधाकुट्टिमतलः प्रपुष्पितमहीरुहः मत्तोद्घुष्टद्विजगणः पताकाभिरलङ्कृतः चन्दनोदकसंसिक्तो नानाकुसुमभूषितः बह्वशोभतसेनायाः पन्थाः सुरपथोपमः आज्ञाप्याथ यथाज्ञप्तियुक्तास्तेऽधिकृता नराः रमणीयेषु देशेषु बहुस्वादुफलेषु च यो निवेशस्त्वभिप्रेतो भरतस्य महात्मनः भूयस्तम् शोभयामासुर्भूषाभिर्भूषणोपमम् नक्षत्रेषु प्रशस्तेषु मुहूर्तेषु च तद्विदः निवेशान् स्थापयामासुर्भरतस्य महात्मनः बहुपांसु च याश्चापि परिखाः परिवारिताः तत्रेन्द्रनीलप्रतिमाः प्रतोलीवरशोभिताः प्रासादमाला संयुक्ताः सौधप्राकारसंवृताः पताकाशोभिताः सर्वे सुनिर्मितमहापथाः विसर्पद्भिरिवाकाशे विटङ्काग्रविमानकैः समुच्छ्रितैर्निवेशास्ते बभुः शक्रपुरोपमाः जाह्नवीम् तु समासाद्य विविधद्रुमकाननाम् शीतलामलपानीयाम् महामीनसमाकुलाम् स चन्द्रतारागणमण्डितम् यथा नभः क्षपायाममलम् विराजते नरेन्द्रमार्गः स तदा व्यराजतक्रमेण रम्यः शुभशिल्पि निर्मितः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे 80तमः सर्गः।